अथ श्री हनुमत्कवचस्तोत्रम् अस्य श्रीहनुमत्कवचस्तोत्र महामन्त्रस्य वसिष्ठ ऋषिः अरुष्टुच्छन्दः श्रीहनुमान् देवता मारुतात्मज इति बीजम् अञ्जनासूनुरिति शक्तिः वायुपुत्र इति कीलकम् हनुमत्प्रसादसिद्ध्यर्थे जपे विनियोगः उल्लङ्घ्य सिन्धोः सलिलम् सलीलम् यः शोकवह्निम् जनकात्मजायाः आरायते नैव ददाह लङ्का तम् प्राञ्जलिराञ्जनेयम् मनोजवम् मारुततुल्यमेगम् शिलेन्द्रियम् बुद्धिमताम् वरिष्ठम् वादात्मजम् वानरयूथमुख्यम् श्रीरामदूतम् शिरसा नमामि उद्यतादित्यसङ्काशम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम् श्रीयामहृदयानन्दम् हस्तकल्पमहीरुहम् अभयम् वरदम् दोर्भ्याम् कलये मारुतात्मजम् श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् रामनामवरानने नाम वरानने पातौ वायुसुतः पातु रामदूतस्तदङ्गुलीः गुल्भौ हरीश्वरः पातु जङ्घे चार्णवलङ्घनः जानुनी मारुतिः पातु पात्वसुरान्तकः वज्रतनुः पातु जघनम् तु जगद्धितः आञ्जनेयः कटिम् पातु जीवनः उदरम् पातु रुद्गेहि हृदयम् च महाबलः वक्षो बालायुधः पातु स्तनौ चामितविक्रमः पार्श्वौ जितेन्द्रियः पातु बाहु सुग्रीव मन्त्रकृत करा वक्ष जयी पातु हनुमांश्च तदङ्गुलीः पृष्ठम् भविष्यत् ब्रह्मा च स्कन्धौ वरः कण्ठम् पातु कपि श्रेष्ठो मुखम् रावणदर्पः वक्त्रम् च वक्तृप्रवणो नेत्रे देवगणस्तुतः ब्रह्मास्त्रसम्मानकरो भ्रुवौ मे पातु सर्वदा कामरूपः कपोले मे हारम् वज्र नखो शिरो मे पातु सततम् जानकीशोकनाशनः श्रीरामभक्तप्रवरः पातु सरलकळेवरम् मामनिपात